अथ तृतीयोऽध्यायः ध्यानम्। उद्यद्भानुसहस्रकान्तिमरुणां क्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद् वक्त्रारविन्दश्रियम् देवीं बद्धहिमांशुरत्नमुकुटां वन्देरविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद् ध्ययो योद्धुमथाम्बिकाम् स देवीं सर्वर्षेण बवर्ष समरे सुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव सरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चातिसमुच्छ्रितं बिव्याध चैव गात्रेषु छिन्नधन्वा नमासुगै सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यदावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरबिबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चामरस्त्रीदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाद्रुतं हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साक्षिणात् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणां युध्यमानौ ततस्तौ तु तस्मान्नागान्महीगतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणां करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्यां शीलावृक्षादिविर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतं वास्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्दकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्येयमक्षयम् एवं सञ्चीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान्
लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिकां सोऽपि कोपान् महावीर्यः खुरछुन्न महीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णां महीतस्य व्यशीर्यत लाङ्गूलेन हतश्चाब्धिः प्लावयामास सर्वतः दुतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताः शतशो निपेतुर्नभसोऽचलाः इति क्रोधसमाध्मातं मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वै पाशं तं बबन्ध महासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः छिन्नत्ति तावत् पुरुषः खड्गपाणिर्दृश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रति भूधरान् सा च तान् प्रहितास्तेन चूर्णयन्ती सरोत्करैः उवाच तं मदोद्धूतं मुखरागाकुलाक्षरं देव्योवाच गर्ज गर्ज छडं मूढ मधुयावत् पिबाम्यहम् मया त्वैहतेऽत्रैव गर्जस्यन्त्यासु देवता ऋषिरोवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवासीद् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टपुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुरगन्धर्वपतयो ननृतुश्चाप्सरो गणाः। ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिके मनमन्त्रे देवी माहात्म्ये महिषासुरवधो नाम तृतीयः। श्रीजगदम्बार्पणमस्तु।